ओम वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पूर्वस्मिन् पाठे तपरस्तत्कालस्य इति एकं सूत्रम् एवञ्च किं तद् अपरं सूत्रम् आलोचितं स्वं रूपं शब्दस्य शब्दसंज्ञा इति। अद्य यत् सूत्रम् आलोचनीयमस्ति तद्वर्तते येन विधिस्तदन्तस्य इति। येन विधिस्तदन्तस्य तदर्थं पटलं दर्शयामि तावत्। येन विधिस्तदन्तस्य इति एकं सूत्रम्। सर्वादौ अस्माभिः पदच्छेदादिकं क्रियते तर्हि पदच्छेदात् कदाचित् येन विधिः तदन्तस्य इति। येन इति किमस्ति? यद् इति सर्वनाम वर्तते, तस्मात् परं तृतीया इति एकम्। विधिः विधिः इति विधानं विधिः क्रिया अपि च तदन्तस्य इति अस्ति। तदन्तस्य तत्र सः अन्तः यस्य सः तदन्तः। अन्तः अथवा अन्ते यस्य सः अन्ते यस्य सः तदन्तः। एवम् एवञ्च स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रात् स्वं रूपम् इति अनुवर्तते। तेन येन विधिः तदन्तस्य स्वं रूपम् इति पदानि लब्धानि। स्वं रूपम् इति अनयोः विभक्तिविपरिणामः भवति। तेन स्वस्य रूपस्य इति। एवञ्च संज्ञाप्रकरणे वर्तते अर्थात् संज्ञा भवति। अत्र किं वक्तुम् इष्टम् इति बोद्धव्यमस्ति। येन इति तृतीया अस्ति, सा करणे तृतीया। कर्तृकरणयोस्तृतीया इति सूत्रमेव वर्तते। कर्तृकरणयोः तृतीया तर्हि करणे तृतीया विधानं सम्भवति। अत्र येन इति करणे तृतीया वर्तते। करणं च सर्वदैव करणं क्रियां प्रति एव करणं भवति, अन्यत्र करणं नैव भवति। अत्र का क्रिया? विधिः अर्थात् विधानं। कस्य विधानं? यस्य कस्यापि वा विधानं भवतु, तर्हि या विधानक्रिया अस्ति तां क्रियां प्रति करणं। तत्करणं पाणिनिमुनिः किं करोति? यदा कुत्रचित् कार्यं कर्तव्यं चेत् तत्र एकः प्रकारः वर्तते। पाणिनिमुनिः विशेषणम् उल्लिखति। विशेषणम् उल्लिखति। तद्विशेषणमेव करणम् अत्र गृह्यते। शब्दशास्त्रे विशेषणमेव करणम् इति अत्र गृह्यते। विशेषणद्वारा
करणेन अथवा विशेषणेन करणेन अथवा विशेषणद्वारा पाणिनिमुनिः काञ्चित् क्रियां करोति। का सा क्रिया? अत्र विधानं। विधाने किं भवति? विधिसूत्रं यद् भवति, कस्यचित् लोपः, कस्यचित् योगः, कस्यचित् ह्रस्वः कर्तव्यः, दीर्घः कर्तव्यः, स्वरसन्निवेशः कर्तव्यः इति एवं विधानि, प्रत्ययः, आगमः, आदेशः, लोपः इति एवं रूपेण सामान्यतः कार्याणि भवन्ति। तर्हि तानि कार्याणि विदधाति पाणिनिमुनिः। तानि कार्याणि पाणिनिमुनिः येन करणेन विदधाति तद् करणम् अत्र विशेषणं, तदेव अत्र येन इति पदेन वक्तुमिष्टमस्ति। अधुना यत्र यत्र एवं विशेषणं व्यवहृत्य पाणिनिमुनिः कार्यं विदधाति, व्याकरणशास्त्रीयं यत् कार्यं तद् विदधाति, तदा तदा तस्य विशेषणस्य कः अर्थः? तर्हि तस्य विशेषणस्य अर्थः भवति तद् विशेषणम् अत्र तदन्तस्य इति यः विग्रहः प्रदर्शितः वर्तते, तदन्तस्य इति विग्रहः प्रदर्शितः किल उपरि, येन विधिस्तदन्तस्य प्रवर्तते, एवम् अयं विग्रहः प्रदर्शितः। तर्हि अत्र अस्मिन् विग्रहे तद् इत्यनेन किं ग्राह्यं? तत् सः अन्ते अथवा तद् अन्ते इत्यपि भवितुमर्हति। तद् तत् किं तद् यत्? तर्हि विशेषणम् अन्ते यस्य सः तदन्तः इति अर्थः भवति। तर्हि विशेषणं संज्ञा भवति। संज्ञा, विशेषणं भवति संज्ञा। कस्य इति चेत् विशेषणं यस्य विशेष्यस्य अन्ते भवति तस्य संज्ञा भवति। एवञ्च स्वस्य च रूपस्य इति अर्थः आयाति। विशेष अत्र संज्ञा का? संज्ञा विशेषणं कस्य? विशेषणं यस्य अन्ते अस्ति तस्य, एवञ्च स्वस्य रूपस्य। एकम् उदाहरणं स्वीकुर्मः चेत् किञ्चित् स्पष्टं भवति। अचो यत् इति एकं सूत्रं भवति। अचो यत् इति सूत्रम्। इतः पूर्वं धातोः इति अधिकारः भवति। तस्मात् धातोः अचः यत् इति पदानि लभ्यन्ते। धातोः इति अ, पंचमी वर्तते। पंचम्याम् एकवचनम् इति एवं प्रदर्शयिष्यामि। पंचमे एकवचनम्। अचः इत्यपि पंचम्याम् एकवचनं बोद्धव्यम्। साधु। यत् इति प्रथमा वर्तते। प्रथम एकवचनं तस् वचनं, तस्मात् तत् विधेयमस्ति। यत् प्रथमान्तं भवति तद् विधेयमस्ति, अर्थात् यत् इति प्रत्ययः कर्तव्यः अस्ति इति अत्र यत् इति प्रथमान्तपदेन अवगम्यते। यत् इति प्रथमान्तमस्ति तर्हि तस्य अर्थः भवति यत् इति प्रत्ययः कर्तव्यः, विधेयः इति अर्थः आगतः। अतः अत्र किम् अवशिष्यते? धातोः अचः इति द्वयमपि पञ्चम्यन्तं वर्तते। सूत्रे साक्षात् किं गृहीतं पाणिनिना? साक् तर्हि अत्र एकः विषयः बोद्धव्यः। सूत्रे यानि यानि पदानि दृश्यन्ते तानि कथम् आयान्ति? तत्र एकः प्रकारः वर्तते, साक्षात् उल्लिखितानि। तस्मिन् सूत्रे एव यत् पदम् उल्लिखितमस्ति, उच्चारितमस्ति, तत्पदं साक्षात् उल्लिखितं तर्हि इति एकः प्रकारः वर्तते। द्वितीयः, परिभाषया उपस्थापितानि पदानि आयान्ति। परिभाषा प्रकरणम् एतावता नैव आलोचितं, तस्मात् परिभाषाः किं कुर्वन्ति इति वयं न जानीमः। तथापि परिभाषाणां विषये एकः पक्षः वर्तते। परिभाषाः पदानि उपस्थापयन्ति, तत्र तत्र योग्यस्थले तत्तत् पदं परिभाषया प्रदीयते इति परिभाषायाः कार्यं भवति। तस्मात् बहुत्र परिभाषा द्वारा पदं प्रदीयते। तत् परिभाषया दत्तं पदमेव परिभाषया उपस्थापितं पदम् इति उच्यते। तदपि आयाति। ततः परम् अधिकारात् लब्धं, क्वचित् अधिकारः वर्तते। अस्माभिः अधिकारसूत्राणि कानि तत्र तदा आलोचितमस्ति।
यत् अधिकारः स्वस्थाने अर्थबोधं कर्तुम् असमर्थः, परन्तु उत्तरोत्तर सूत्रेषु यदा तस्य योगः भवति तदा तत्र तत्र अर्थदाने समर्थो भवति। प्रत्ययः परश्च इति एवं केचित् अधिकाराः सन्ति। तर्हि अधिकारादपि पदं लभ्यते, अनुवृत्तिद्वारा पदं लभ्यते। अनुवृत्तिः का इति अस्माभिः तद् आलोचितमेव वर्तते। एतावता बहूनि सूत्राणि गतानि, तस्मात् अनुवृत्तिः का भवति इति विषयस्तु गतः। तस्मात् सूत्रे किमपि पदं साक्षात् उल्लिखितं नास्ति, परन्तु अर्थकरणसमये तत्पदं यदि तत्र दृश्यते तर्हि तत्र तत्पदं परिभाषया आगतं स्यात्, अधिकारात् लब्धं स्यात्, अनुवृत्त्या लब्धं स्यात्, कदाचित् आक्षेपात् लभ्यते। तत्पदम् आक्षेपात् लब्धुं शक्यते। कः आक्षेपः इति चेत् येन विना यद् अनुपपन्नं तत् तेन आक्षिप्यते इति एकः नियमः। येन विना यद् अनुपपन्नं तत् तेन आक्षिप्यते। यथा पीनो देवदत्तो दिवा न भुङ्क्ते इति एकं वाक्यम्। पीनो देवदत्तो दिवा न भुङ्क्ते, अर्थात देवदत्तः नाम कश्चित् जनः वर्तते, सः पीनः वर्तते, अर्थात स्थूलः वर्तते, पीनः स्थूलः, परन्तु सः दिवा न भुङ्क्ते, अर्थात सूर्योदयात् सूर्यास्तं यावत् न भुङ्क्ते, न किमपि खादति। तथापि स कथं पीनः भोः? भोजनं विना पीनत्वं, यदि रोगेण न भवति तर्हि भोजनं विना पीनत्वं नैव सम्भवति, कथं स्थूलः भवेत्? तर्हि अयं रात्रौ भुङ्क्ते इति आक्षिप्यते। इदम् अनुपपत्ति प्रमाणं यद् वेदान्ते वर्तते तद् इदमेव वर्तते। यद् येन विना यद् अनुपपन्नं तत् तेन आक्षिप्यते इति अत्र व्यवस्था वर्तते। एवं सूत्रेषु क्वचित् क्वचित् येन विना किमपि तत्र पदम् अथवा कश्चित् अर्थः कार्यम् अनुपपन्नं भवति, नैव सम्भवति, तर्हि तस्य आक्षेपः कर्तव्यः भवति इति आक्षेपादपि कदाचित् पदानि लभ्यन्ते। एवञ्च अध्याहार अध्याहारेण लब्धं पदम् इति षट् प्रकाराः सन्ति। अध्याहारः इत्यस्य अर्थः यथा सूत्रे सामान्यतः क्रियापदं किमपि उच्चारितं न दृश्यते। अन् अत्यल्पसूत्रेषु क्रियापदं वर्तते, परन्तु हलन्त्यं वृद्धिरादैश् अदेङ्गुणः कुत्रापि क्रियापदं नास्ति, परन्तु इदम् एकं वाक्यं ग्राह्यं भवति। एवञ्च वाक्ये किं वाक्यं चेत् एकतिं वाक्यम् इति लक्षणं वाक्यस्य कृतमस्ति पतञ्जलिना। तर्हि तदेव वाक्यं यत्र एकः तिङ् आवश्यकः, तिङ् इत्यस्य अर्थः तिङन्तं पदम् आवश्यकं, परन्तु वृद्धिरादैच् इत्यत्र न किमपि तिङन्तं पदं, तर्हि तत्र किं क्रियते? भवति, अस्ति, वर्तते, विद्यते इति किमपि उचितं पदं तत्र गृह्यते, अथवा भवतु, स्यात् इति तत्तत् लकारस्य यस्य कस्यापि लकारस्य गृह्यते चेत् चिन्ता नास्ति। सामान्यतः लट् लकारस्य गृह्यते, अथवा विधिलिङ्ग् लकारस्य, अथवा किं तत् लोट् लकारस्य पदं तत्र गृह्यते। भावस्तु प्रायः समानः भवति। तर्हि वृद्धिः आत् ऐच् भवति। वृद्धिः का इति चेत् आ ऐ औ इति वृद्धिः भवति अथवा भवतु इति एवम् अर्थः तत्र भवति। तर्हि अत्र वाक्ये सर्वदैव कस्यचित् क्रियापदस्य अध्याहारः कर्तव्यः भवति, तस्मात् तादृशं पदम् अध्याहारलब्धम् इति वक्तुं शक्यते। इति एवं षड्भिः प्रकारैः पदानि लभ्यन्ते। सूत्रे यत् पदं न दृश्यते, किं तत् वृत्तौ यानि पदानि दृश्यन्ते तानि एवं प्रकारैः लब्धुं शक्यानि भवन्ति। तर्हि अत्र धातोः अचः इत्यदस्माकं स्थलमस्ति, तद् अग्रे वयं नयामः। धातोः अचः एवञ्च यत् इति एवम् आगतं। तर्हि यत् इत्यस्य सम्प्रति चिन्ता कर्तव्या नास्ति। धातोः अचः इत्येव वर्तते। धातोः इत्यपि पञ्चम्यन्तम्, अचः इत्यपि पञ्चम्यन्तं। तेन किं भवति? तर्हि सामान्यतः एकं
यदा समान विभक्तिकं पदद्वयं भवति तदा किं भवति? एकं विशेषणम् अपरं विशेष्यम् इति सामान्यतः इष्टं भवति। यथा सुन्दरः रामः, तर्हि एकं विशेषणबोधनार्थम् अपरञ्च विशेष्यबोधनार्थम् आगतम् इति तत्र मन्यामहे। अनयोः सामान्यरूपेण अभेदान्वयः भवति इति वयं जानीमः। अभेदान्वयः भवति, परन्तु व्याकरणशास्त्रे अत्र पाणिनीयतन्त्रे अभेदान्वयः अपि क्वचित् भवेत्, परन्तु सामान्यतः अभेदान्वयः न भवति। किं तर्हि भवति तदेव अत्र वक्तव्यमस्ति। किं तर्हि वक्तं? तर्हि अत्र धातोः अचः, अत्र अचः इति विशेषणम् कथमिदं निर्णीतम् इत्यपि एकः विषयः भवति। कथमिदं निर्णय? एकं तु अत्र सूत्रे साक्षात् उल्लिखितं तत् सामान्यतः विशेषणं। सूत्रे साक्षात् किम् उल्लिखितमस्ति? अचो यत् इति सूत्रं, तस्मात् अचः इति विशेषणं संभवति। एवञ्च अनुवृत्त्या लब्धं यदस्ति तद् विशेष्यं संभवति, परन्तु सर्वदैव एवमेव भवेत् इत्यपि नास्ति। क्वचित् अनुवृत्त्या लब्धमपि अथवा परिभाषया उपस्थापितम् अपि विशेषणं भवितुमर्हति। तर्हि कथम् अत्र निर्णेयम्? तत्र एवं प्रश्नः कर्तव्यः। अग्रे गत्वा किं कर्तव्यमस्ति? कः कस्य अवयवः इति अत्र एकः प्रश्नः कर्तव्यः। कः कस्य अवयवः? तर्हि किम् अच् धातोः अवयवः अथवा धातुः अचः अवयवः? अच् इत्यनेन किं ग्राह्यमस्ति? यः कोऽपि स्वरः, एकः एव स्वरः, न तु स्वरसमुदायः। किं धातुः कस्यापि स्वरस्य अवयवः भवति? नैव, एवं तु न सम्भवति। धातोः अवयवः स्वरः सम्भवति वा? सम्भवति। तर्हि यः अवयवः सम्भवति तर्हि स तत्र विशेषणत्वेन ग्राह्यः। तस्मात् अचः इति विशेषणार्थम् आगतम् इति निर्णेयम्। तर्हि इदम् आगतं किं विशेषणम् इति अत्र बोद्धुं शक्यते। अधुना अचः इत्यनेन अत्र पञ्चमी वर्तते। तर्हि अच् इति यत् मूलमस्ति अच्, अच् इत्यत्र ये वर्णाः सन्ति अ इ उ सर्वेपि स्वराः सन्ति, चिन्ता नास्ति। तर्हि अच् इत्यनेन ये वर्णाः अत्र अस्माभिः अवगम्यन्ते, गृह्यन्ते, तत्र यः कोऽपि अच् सः संज्ञा भवति। अच् भवति संज्ञा। कस्य संज्ञा? सा सः अच्, अयं यः अच् अस्ति, अच् सः अच् यस्य अन्ते, कस्य अन्ते? तर्हि यस्य विशेष्यस्य अन्ते, तर्हि तत् धातोः अन्ते, यस्य धातोः अन्ते भवति तस्य संज्ञा भवति। अत्र किम् आगतम्? अच् संज्ञा वर्तते। कस्य संज्ञा? सः अच् यस्य अन्ते अस्ति तस्य संज्ञा भवति। तर्हि एकम् उदाहरणं स्वीकुर्मः। चि इति धातुः वर्तते, भू इति धातुः वर्तते। तर्हि चि इति धातोः अन्ते अच् अस्ति, भू इति धातोः अन्ते अच् अस्ति। तर्हि अयम् अच् तत्र चि इति धातोः संज्ञा भवति, ची धातोः संज्ञा भवति। अर्थात् अच् इत्यनेन किं बोद्धव्यं चेत् अच् यस्य धातोः अन्ते अस्ति तादृशः धातुः बोद्धव्यः। तर्हि किम् आयाति तेन? अजन्तः धातुः। धातोः अचः इत्यस्य कः अर्थः भवति? अजन्तः धातुः। एवञ्च पञ्चमी अपि वर्तते, तस्मात् अजन्तात् धातोः पञ्चमी त्यागः न कर्तव्यः, तस्मात् तत्र अजन्तात् धातोः इति कर्तव्यं स्यात्। एवञ्च तत्र स्वस्य च रूपस्य इत्यपि अस्ति। स्वस्य च रूपस्य इत्यस्य अर्थः भवति यदि तथा धातुः अस्ति यत्र एकः एव अच् वर्तते, तर्हि किं कर्तव्यम्? चि इत्यत्र इकारः अन्ते अस्ति, भू इत्यत्र ऊकारः अन्ते अस्ति, तर्हि अत्र
अन्तः तदा एव उच्यते यदा किमपि पूर्वं वर्तते, परन्तु यथा इण् गतौ इति धातुः वर्तते, तत्र इ इत्येव धातुः, तर्हि अत्र अच् अन्ते यस्य, तर्हि पूर्वं किमपि नास्ति, तस्मात् उक्तं स्वस्य च रूपस्य इत्यपि ग्राह्यम्। एवं तर्हि एवं रूपेण तत् अयमेकः अर्थः वर्तते। अन्यत्र अस्य एवम् अर्थः कर्तव्यः भवति वस्तुतः। यथा एकम् उदाहरणं स्वीकुर्मः। कश्चित् यानचालकः वर्तते, यानचालकं प्रत्युक्तं यत् यानमानय, तर्हि सः किं करोति, यानचालकः किं करोति इति चेत् यानचालकः यत् तस्य यानस्य चालकस्य यद् आसनं तत्र उपविश्य आयाति, तर्हि तद्वदत्र यद् विशेषणम् अचः इति यद् विशेषणम् अस्ति तेन कार्यमुक्तं, विशेषणद्वारा कार्यमुक्तं, तर्हि इदं विशेषणं किं कुर्यात्, अच् यस्य अन्ते वर्तते तादृशं विशेष्यम् आनीय दद्यात्, गृह्णीयात्, तस्य संज्ञा भवेत् इति अत्र अर्थः कर्तव्यः भवति। अचो यत्, तर्हि सामान्यतः अत्र इदं यद् वर्तते तत्र इदं यत् करणं तदुच्यते तदन्तविधिः। व्याकरणशास्त्रे इदमेव तदन्तविधिः इति पदेन प्रसिद्धमस्ति, तदन्तविधिः। तत्र किं किं कर्तव्यं भवति, तर्हि सकलपदलाभः इति प्रथमं, सर्वाणि पदानि लब्धव्यानि। तदनन्तरं किं द्रष्टव्यं, किमपि पदद्वयं समानविभक्तिकम् अस्ति न वा इति द्रष्टव्यं, समानविभक्तिकम्, परन्तु तत् सप्तमीं विना। यदि पदद्वयं वर्तते, समानविभक्तिकम् अस्ति, परन्तु सप्तम्यां वर्तते, तर्हि तन्न ग्राह्यम्। अन्यत्र प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी यस्यां कस्याञ्चित् विभक्तो भवतु, तत् पदद्वयं यदि समानविभक्तम् अस्ति तर्हि तत्र द्वयोः पदयोः मध्ये एकं विशेषणं स्यात्, अपरं च विशेष्यं स्यात् इति सामान्यतः द्रश्चिन्तनीयं भवति। अपरं च विशेष्यम्। एवं स्थितौ किं कर्तव्यं, तथा विशेष इदं यत् विशेषणमस्ति तद् संज्ञा, विशेषणं संज्ञा भवति। कस्य संज्ञा भवति, विशेषणं यस्य अन्ते अस्ति तस्य। तर्हि अत्र सामान्यतः उच्यते तदादि तदन्त, तदादि तदन्त इति निष्कर्षः भवति। तदादि तदन्तः अर्थात् विशेषणं यस्य विशेष्यस्य अस्ति तद्विशेष्यम् आदिः, विशेष्यं विशेष्यतः आरम्भः कर्तव्यः, विशेष्यम् आदिः। एवञ्च अन्ते किं स्यात्, विशेषणम् अन्ते। तर्हि तथा समुदायः ग्राह्यः यस्य आदिः विशेष्यम् अस्ति, अन्तः विशेषणम् अस्ति, तादृशः समुदायः भवति तदादि तदन्त समुदायः। ईदृशस्य समुदायस्य संज्ञा भवति विशेषणम् इति। तर्हि इदमत्र उच्यते तद तदा तदादि तदन्त विधिः। एवमेव व्याकरणे तदादि विधिरपि कश्चित् अस्ति, तदादि विधिः। तदादि विधिः लघियान् वर्तते। तदादि विधिः किं कर्तव्यं, सकलपदलाभः। ततः परमेव चिन्ता कर्तव्या, सकलपदलाभः। ततः परं किं, किमपि पदद्वयं सप्तम्यन्तम् अस्ति न वा द्रष्टव्यम्। तयोः एकं वर्णबोधकम् अथवा तदेव उच्यते अल्बोधकम् अस्ति चेत् किं कर्तव्यं, यद् अपरम् अवशिष्टं पदमस्ति, अवशिष्टं पदं तस्य यः अर्थः सः कथं ग्राह्यः,
तस्य आदौ अयं वर्णः स्यात्। हम्म? अयं यः वर्णः अल्बोधकं पदमस्ति, अयं वर्णः अवशिष्टस्य अवशिष्ट अवशिष्ट बोध्यस्य आदौ स्यात्। एवम् एकम् उदाहरणं स्वीकुर्मः। वान्तो यी प्रत्यये इति एकं सूत्रमस्ति। वान्तः, वकारः अन्ते यस्य सः वान्तः, यी इति य इति वर्णस्य सप्तमी क्रियते चेत् ई भवति। यथा मरुत् शब्दस्य मरुति भवति, मरुत् शब्दस्य मरुति, तद्वत् अत्र केवलं यकारस्य सप्तमी चेत् यी इति भवेत्। एवञ्च प्रत्यये इत्यपि सप्तम्यन्तं वर्तते। वयम् अत्र किं पश्यामः, पदद्वयं सप्तम्याम्, एकं च केवलं वर्णबोधकम्। एकस्यैव वर्णस्य सप्तमी किल, तेन अत्र अन्ततो गत्वा किं लभ्यते, एकः एव वर्णः लभ्यते। अपरम् अवशिष्टं पदं किं, तर्हि तत् अस्ति प्रत्यये। तर्हि अत्र किं बोद्धव्यं, तदादिविधिः क्रियते चेत् तथा प्रत्ययः ग्राह्यः यस्य आदौ, यस्य प्रथमः वर्णः यकारः स्यात्, तर्हि यादि प्रत्ययः इत्यर्थः आयाति। सप्तमी तु स्यादेव, सप्तमी न गच्छति, तस्मात् यादि प्रत्यये इति एवम् अर्थः आयाति। अर्थात् तथा प्रत्ययः ग्राह्यः यस्य प्रथमः वर्णः यकारः वर्तते, तर्हि एवं रूपेण अयं यः विधिः भवति सः तदादिविधिः इति कथ्यते। किं तत्र कृतं, पदद्वयं सप्तम्यन्तम्, एकं वर्णबोधकम् अथवा अल्बोधकम्। अल्बोधकम् इति विषये किञ्चित् वदामि। यथा अच् इति वर्तते, तर्हि वस्तुतः अच् इत्यनेन अ इ उ ऋ लृ इति सर्वेपि स्वराः बोध्यन्ते, तथापि व्यवहारे एककालं सर्वे स्वराः न उपस्थिताः भवन्ति, नापि ग्राह्याः भवन्ति। किं तर्हि कर्तव्यं भवति, कश्चित् एकः एव स्वरः ग्राह्यः भवति। यद्यपि अच् इत्यत्र नवस्वराः सन्ति, तथापि तत्र लक्षणया किं कर्तव्यं भवति, व्यवहारे एकदा एकः एव स्वरः, तस्मात् अच् इति अल्बोधकं पदं भवति। अच् इति अल्बोधकम्। यी इति सब यकारस्य सप्तमी वर्तते, तर्हि य वर्णः एव अत्र बोध्यते, तस्मात् इदमपि अल्बोधकम् अथवा वर्णबोधकम् एव पदमस्ति इति एवं रूपेण अत्र तदादिविधिः भवति। यी कथम् अल्बोधकम्? यी कथम् अल्बोधकं भवति? अल्बोधकम् य इति एकस्यैव वर्णस्य सप्तमी किल, तर्हि यथा मरुत् इति वर्तते, मरुति इति सप्तमी कृता चेत् सप्तम्याः अपसारणेन किं लभ्यते, मरुत् लभ्यते। तर्हि मरुत् इत्यस्य सप्तमी, तर्हि यथा मरुति इति, यथा रामे इति गृहे कर्तव्यं, तर्हि गृहं यद् वर्तते तद् उपरि, तर्हि यकारः वर्तते तस्य सप्तमी यकारोपरि, तर्हि एकः एव वर्णः अस्ति किल। यी इत्यनेन कस्य उपरि किम् अधिकरणं, तर्हि यकारः एव अधिकरणम् इत्येव ग्राह्यं भवति। तस्मात् यी इति अल्बोधकम् अस्ति। एवं तर्हि तत्र इण् इति यद् उदाहरणमस्ति, इण् इति उदाहरणं दत्तं, तत्र णकारः अन्ते स तु इत्संज्ञकः वर्तते। इ इत्येव धातुः, इण् इत्यत्र इ इत्येव धातुः, नकारस्तु इत्संज्ञकः अनुबन्धः वर्तते, तस्मात् तत्र चिन्ता नास्ति। एवम् अस्तु तर्हि।